अत्र 555 श्लोक संख्या प्रयत्नैरस्तोकैः परिचित कुतर्क प्रकारः सभायां वाचाटाः शुचिकटुरटन्तो घटपटान् न लज्जन्ते मन्दाः स्वयं इत्युक्ते परिचित कुतर्क न श्रूयते स्वामी। नानु सोल्लल इप्पதான் ஆரம்பிக்கிறேன் परिचित कुतर्क प्रकरणाः परिचित कुतर्क प्रकरणाः इत्युक्ते जल्पं वितण्ड इत्यादिभिः वाण्याः श्रीदेव मध्ये मध्ये न श्रूयते स्वामी। मध्ये मध्ये இல்ல மேடம் நடுவுல இந்த இது கனெக்ஷன் லாஸ்ட்னே வருது அதனால நிறுத்திட்டேன் நான் சரி சொல்லல वाचाटः वाचाटः नाम किं वाण्या किमपि कथयन्तः वाचालः इति एवं अस्तोकैः प्रयत्नैः नाम त्रिचतुराणां पदानां नाम न्यायशास्त्रे अवच्छेदकः अवच्छेद्यं प्रतियोगी अनियोगी गडः पडः इत्यादि शब्दाः एव प्रयुज्यन्ते कतिपय पदोकान् विदतः कानिचन पदान्येव विदन्ति प्रयोगं कुर्वन्तः सभायां सभा मध्ये किं कुर्वन्ति शुचिकटु यथा श्रोत्र कठोरतया गडः पडः पर्वतः वन्यमान् इत्यादि रूपेण रटन्तः रटन्ति नाम वेगः यदा शब्दं करोति तद्वत् रटन्तः नैयायिकाः स्वयं न लज्जन्ते स्वयं न लज्जां वहन्ति न जिक्रेमि विबुधः जिक्रेमि इत्युक्ते न तत्र लज्जामपि न स्वयमपि न लज्जन्ते विबुधानपि न पण्डितजनाः अपि लज्जावहाः भवन्ति किम् एषः नैयायिकः एवमेव गडपड इत्यादि एव शब्दान् प्रयुङ्क्ते किं भोः इति ते तावत् लज्जां कुर्वन्ति स्वयं लज्जा नास्ति तेषां नैयायिकानां श्रोतॄणां पण्डितानामपि लज्जाम् उत्पादयन्ति इति अत्र न्यायशास्त्रविषये तत्र कृशानुना दोषः आरोपितः इदानीं विश्वावसु वयस्य विविध उपकार विधायकान् नैयायिकान् मावंस्तः नाना प्रकारेण ये शास्त्रान्तरे प्रयोगं कर्तुं प्रवेष्टुम् उपकारं ये कुर्वन्ति नैयायिकाः तान् मा दूषयतु इति वर्णयति किं मोहं ऋणद्धि विमली कुरुते च बुद्धिं सुते च संस्कृतपद व्यवहार शक्तिं छात्रान्तरा अभ्यसन योग्यतया युन्नकारं पश्यन्तु स्वामी तर्कश्रमः तर्कशास्त्रे यः महान् श्रमः कृतः अभ्यासः कृतः किं करोति मोहं ऋणति बुद्धिभ्रमं विनाशयति बुद्धिं विमलीकुरुते अस्माकं बुद्धिमपि निर्मलतां जनयति मान्दादिदोषं विना निर्दोषं करोति अस्तु संस्कृतपद व्यवहार संस्कृत पदे नाम परिशुद्ध पदानां प्रयोगे व्यवहारे च सामर्थ्यं
प्रदर्शयति प्रकटयति जनयति अनन्तरं किं करोति शास्त्रान्तराभ्यास व्याकरणादि शास्त्रेषु अभ्यासं कर्तुं योग्यतां ददाति ततः एव लोके तर्कशास्त्रम् उपकारणं किं तर्कशास्त्रम् अन्येषां शास्त्राणाम् अध्ययने उपयोगाय न भवति वा द्राविडभाषायां किञ्चित् वदामि யார் ஒருத்தன் தர்க்க சாஸ்திரம் படிக்கிறானோ அவனுடைய புத்தியானது சுத்தமானது அவனுடைய பிரயோகங்கள் संस्कृत पदं பிரவர்த்திக்கிறதுக்கு யோகியதையானது இப்படிப்பட்ட சாஸ்திரம் ஏன் உபகாரம் பண்ணாதுன்னு கேட்கிறாள் அடுத்த ஸ்லோகம் प्रायः काव्यैः गमितवयसः पाणिनीयाम्बुरासे प्रायः नाम प्रायः सर्वेपि जनाः काव्यैः गमितवयसः काव्यग्रन्थानाम् अभ्यासेनैव कालं यापितवन्तः वयोपि जातः एवं पाणिनीयाम्बुरासे के परज्ञः पाणिनीयं नाम महाशास्त्रं व्याकरणशास्त्रं तादृशसमये आसमाप्ति व्याकरणशास्त्रे एव निष्णाताः भवतु अपरिगलितम् अनभ्यस्तम् न्यायशास्त्रं येन पुरुषेण सभायां पक्षद्वयरूपम् उपस्थापितं तादृश एव न्यायशास्त्रे वादारम्भे वदितुं मनसो वाक्यमेकं सभायां यदि एकं वाक्यं न्यायशास्त्र अध्येता वदाति चेत् नाम अत्र एतावत् हलो एतावत् न्यायशास्त्रम् एकं वाक्यमपि न पठितवान् तथापि सः व्याकरणे पण्डितः भवतु साहित्यशास्त्रे निपुणो वा भवतु परन्तु न्यायशास्त्रं न अधीतं चेत् तेन सभायां किमपि वक्तुं न शक्यते इति न्यायशास्त्रस्य महिमा वर्णिता कविना श्लोकार्थः अवगतो वा मैडम काव्यज्ञाனம் இருக்கட்டும் பாணி மகா வியாக்கரண பண்டிதனா இருந்தாலும் என்னாச்சு சபையில வாதாரம்பம் பண்ணணும்னா வாக்கியம் சொல்லணும்னா நியாய சாஸ்திரம் அத்தியனம் பண்ணிருக்கணும் அப்படி பண்ணலன்னா அவனுடைய நாக்கானது நர்த்தனம் ஆடும் சொல்றதுக்கே அப்படின்னு இந்த அவஸ்தையை பார்க்கணுமான்னு கேட்கிறான் புரிஞ்சுதா அவகதம் வா புரிஞ்சுது சுவாமி ஹலோ புரிஞ்சுதா புரிஞ்சுது சுவாமி अपरि अनंतर श्लोकः अपरीक्षित लक्षण प्रमाणैः अपत्र युक्ति जालैः अलमेतैर् अनधीत तर्कवेद्यैः पश्यन्तु अपरिज्ञ यत् न्यायशास्त्रं यत् न्यायशास्त्रं न अनभ्यस्तं न अभ्यासं कृतं लक्षणं किमिति असाधारण धर्म लक्षणं वा प्रमाणं प्रत्यक्षं माडादि प्रत्यक्ष माडादि द्रव्य गुण कर्म सामान्य विशेष समवाय
इत्यादि पदार्थज्ञानमपि न जातं तादृशरूपेण अवशीकृतजैत्रयुक्तिजालैः जयशीलानां वादानाम् अनधीता वर्तते तर्कशास्त्रैरेव तर्कशास्त्र अधीता एव सर्वं प्राप्तुं शक्यते नाम न्यायशास्त्रे एते विषयाः प्रतिपादिताः किं किं लक्षणं लक्षणं नाम किं प्रमाणं नाम किं परामर्शो नाम कः पदार्थाः कति यदि एतत् सर्वं ज्ञानं नास्ति पदार्थस्वरूपाणां ज्ञानं नास्ति एवं जय तस्यच्छति तो श्रूयते वा मैडम हेलो किमपि न श्रूयते मैडम किमपि न श्रुतं वा एतावता मैडम आं स्वामिन् किमपि न श्रुतं वा किमपि एतद् पद्यविवरणं न श्रुतम् एवं वा एकक्षणम् अपरीक्षितलक्षणप्रमाणैः अपरामृष्टपदार्थसात्ततत्त्वैः अवशीकृतजैत्रयुक्तिजालैः अलमेतैः अनधीततर्कविद्यैः अत्र यानि न्यायशास्त्रप्रतिपादितानि तानि सर्वाणि न अस्माभिः ज्ञाता चेत् तदा किं भवति इत्युक्ते तस्य जीवनं व्यर्थं किं कथं किं किं ज्ञातव्यं लक्षणज्ञानं नास्ति प्रमाणविषयकज्ञानं नास्ति पदार्थसार्थज्ञानं नास्ति चैत्रयुक्तिजालमपि नास्ति हेतुभूतं वादः जल्पः वितण्डः इत्यादि ज्ञानं नास्ति चेत् अनधीततर्कविद्यैः तर्कशास्त्रं न अधीतं चेत् किं प्रयोजनं तर्कशास्त्रम् अवश्यम् अध्येयम् इति अस्य श्लोकस्य अर्थः अनन्तरम् अद्भुतस्तर्कपातो धीरगाधो यस्य वर्धकः अक्षपादोतमस्पृष्ट्वकलङ्गः कलानिधिः स्वामी अद्भुतः अद्भुतो नाम आश्चर्यं न्यायशास्त्रमेव समुद्रं तत् समुद्रं कथं वर्तते इत्युक्ते अगाधः अगाध अद्भुत आश्चर्य कथं वर्तते कुतः यस्य तर्कसमुद्रस्य वर्धकः अन्धकारेण प्रागुणा स्पृष्टः अक्षाणि इन्द्रियाण्येव विद्यमानाः गौतममुनिः अक्षपादः इति न्यायशास्त्रस्य प्रणेता महर्षि वर्तते तत्र निष्कलङ्कः षोडशकलानां निधिः चन्द्रः वर्तते नाम चतुष्षष्टिकलाः अपि न्यायशास्त्र न ज्ञातुं शक्यते इति तात्पर्यम् न्यायरूपी सागरं तावत् अतीव गंभीरं वर्तते तस्य वर्धनाय अज्ञानशून्यं निरपवादं चतुर्दशकलायाः निधिभूतः गौतममहर्षिः चन्द्रो वर्तते तत्र चन्द्रस्य चतुर्विंशतिकलानायकः इति एकं नाम वर्तते अतः तादृशरूपेण इति अत्र विचारः एतावत्पर्यन्तमस्तु अनन्तरम् आगामि सप्ताहे पश्यामः ओके स्वामी।